श्रीमद्रामायणे सुन्दरकाण्डे चतुःपञ्चाशः सर्गः। वीक्षमाणस्ततो लङ्कां कपिकृतमनोरथः वर्धमानसमुत्साहः कार्यशेषम् अचिन्तयत्। किं तु कल्ववशिष्टं मे कर्तव्यम् इह साम्प्रतं यदेषां रक्षसां भूयः सन्तापजननं भवेत्। वनं तावत् प्रमथितं प्रकृष्टा राक्षसा हताः बलैकदेशक्षपितः शेषं दुर्गविनाशनं। दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम् अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सबलश्रमः। यो ह्ययं ममलाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणं न्यायं कर्तुमेभिर्गृहोत्तमैः तदप्रदीप्तलाङ्गूलः स विद्युदिवतो यदः भवनाग्रेषु लङ्काया विचचार महाकपिः। गृहाद्गृहं राक्षसानाम् उद्यानानि च वानरः वीक्षमाणो ह्यसन्द्रस्तः प्रासादां च चचारसः। अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् अग्निं तत्र स निक्षिप्य श्वसनेन समो बली। तदोऽन्यत् पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् मुमोच हनुमानग्निं कालानलशिखोपमं। वज्रदंष्ट्रस्य च तदा पुप्लुवे स महाकपिः शुकस्य च महातेजाः सारणस्य च धीमतः। तथा चेन्द्रजितो वेश्म ददाह हरियूतपः जम्बुमाले सुमालेश्च ददाह भवनं ततः। रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च ह्रस्वकर्णस्य दंशस्य रोमशस्य च रक्षसः। युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च करालस्य विशालस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि यज्ञशत्रोश्च भवनं ब्रह्मशत्रोस्तथैव च नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः। वर्जयित्वा महातेजा विभीषणगृहं प्रति क्रममाणक्रमेणैव ददाह हरिपुङ्गवः। तेषु तेषु महार्हेषु भवनेषु महायशाः गृहेषु वृद्धिमतां वृद्धिं ददाह स महाकपिः। सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससादात लक्ष्मीवान् रावणस्य निवेशनं। ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसङ्काशे सर्वमङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितं। ननाद हनुमान् वीरो युगान्ते जलदो यथा श्वसनेन च संयोगात् अतिवेगो महाबलः। कालाग्निरिव सन्दीप्तः प्रावर्धत हुताशनः प्रवृद्धमग्निं पवनः तेषु वेश्मस्वचारयत्। आभूत्स्वसनसंयोगात् अतिवेगो हुताशनः। तानि काञ्चन जालानि मुक्तामणिमयानि च भवनानि व्यशीर्यन्त रत्नवन्ति महान्ति च। तानि भग्नविमानानि निपेतुर्धरणीतले भवनानीव सिद्धानाम् अम्बरात् पुण्यसंक्षये। तानि भग्नविमानानि निपेतुर्धरणीतले भवनानीव सिद्धानाम्
अम्बरात् पुण्यसंक्षये सद्यज्ञे तुमुलशब्दो राक्षसानां प्रधावतां स्वगृहस्य परित्राणे भग्नो साहोर्जितश्रियां नूनमेषोऽग्निरायातः कपिरूपेण हायिते क्रन्दन्त्य सहसापेतुः तनन्दयधरा स्त्रियः काचित् अग्निपरीदाङ्क्यो हन्येभ्यो मुक्तमूर्धजाः पदन्त्यो रेजिरेभ्यः सौदामिन्यैवाम्बरात् वज्रविद्रुमवैडूर्य मुक्ता रजतसंहितान् विचित्रान् पवनाद्धातून् स्यन्दमानान् ददर्शसः नाग्निस्तृप्यति काष्ठानां तृणानां च यथा तथा हनुमान् राक्षसेन्द्राणां वधे किञ्चिन्न तृप्यति न हनूमद्विषस्तानां राक्षसानां वसुन्धरा न हनूमद्विषस्तानां राक्षसानां वसुन्धरा क्वचित् किंशुकसङ्काशाः क्वचित् चाल्मलिसन्निभाः क्वचित् कुङ्कुमसङ्काशाः शिखावन्ने चकाशिरे हनूमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तद् रुद्रेण त्रिपुरं यथा तदस्तु लङ्कापुरपर्वताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रसार्य चूडावलयं प्रदीप्तो हनूमता वेगवतोपसृष्टः युगान्तकालानलतुल्यवेगः समारुदोऽग्निर्ववृधे विधूमरश्मिर्भवनेषु सक्तो रक्षःशरीराज्यसमर्पितार्चिः आदित्यकोटिसदृशः सुतेजा लङ्कां समस्तां परिवार्य तिष्ठन् शब्दैरनेकैरशनिप्ररूढैः बिन्दन्निवाण्डं प्रबभौ महाग्निः तत्राम्बरादग्निरधिप्रवृद्धो रूक्षप्रभक्किंशुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलावा प्रचकाशिरेभ्राः वज्रीमहेन्द्रस्त्रिदशेश्वरो वा साक्षात्यमो वा वरुणो निलो वा रुद्रोऽग्निरर्को धनदश्च सोमो न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य धातुश्चतुराननस्य इहागतो वानररूपधारी रक्षोभसंहारकरप्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशाय परं सुतेजः अनन्तम् अव्यक्तमचिन्त्यमेकं स्वमायया साम्प्रतमागतं वा इत्येवमूचुर्बहवो विचिष्टा रक्षोगणास्तत्र समेत्य सर्वे सप्राणिसङ्गां सगृहां सवृक्षां दग्धां पुरीं तां सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा शाश्वरता स नागा सपक्षिसङ्गा समृगा सवृक्षा रुरोदधीना तुमुलं सशब्दं हा तातः पुत्रककान्तमित्र हा जीवितं भोगयुतं सुपुण्यं रक्षोभिरेवं बहुधा ब्रुवद्भिः शब्दकृतो घोरधरः स भीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयोधा हनूमतः क्रोधबलाभिभूता बभूव शापोपहतेव लङ्का ससम्भ्रमत्रस्तविषन्नराक्षसां समुज्ज्वलज्वालहुताशनाङ्गितां ददर्श लङ्कां हनुमान् महामनाः स्वयम्भुकोपोपहतामिवावनिम्
भङ्क्त्वा वनं पादपरत्नसङ्कुलं हत्वा तु रक्षांसि महान्ति संयुगे दग्ध्वा पुरीं तां गृहरत्नमालिनीं तस्थौ हनुमान् पवनात्मजः कपिः त्रिकूटशृङ्ग अग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजदादित्य इवांशुमाली स राक्षसांस्तान् सुबहूं च हत्वा वनं च भङ्क्त्वा बहुपादपं तत् विसृज्य रक्षो भवनेषु चाग्निं जगाम रामं मनसा महात्मा तदस्तु तं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टुवुर्देवगणाश्च सर्वे भङ्क्त्वा वनं महातेजा हत्वा रक्षांसि संयुगे दत्त्वा लङ्कापुरीं रम्यां रराजसमहाकपिः तत्र देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः दृष्ट्वा लङ्कां प्रदग्धां तां विस्मयं परमं गताः तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकपिं कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्र सुः देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरकिन्नराश्च भूतानि सर्वाणि महान्ति तत्र जग्मुक्परां प्रीतिमतुल्यरूपाम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे चतुःपञ्चाशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।